किं चिन्तयति भवती किं विचारितवती भवती वनं गत्वा तपं कर्तुम् इच्छति भवती न जानाति किं मनीषा देवता एव निवसति ते तपं कर्तुं न इच्छन्ति पुत्री भवती अतीव सरला अतीव मधुरा च अस्ति भवती वनं न गच्छतु अरण्ये हिंसकः पशुः निशाचरः च अस्ति तव शरीरम् अतीव सुकोमलम् अस्ति पुत्री जननी भवती व्यर्थं चिन्ता करोति तादृशा अभिलाषा तु तथा एव पूर्णा भविष्यति अन्यथा तादृशं पतिम् अहं कथं प्राप्तुं करिष्यामि भवती किं वदति पुत्री त्वमेव मे जीवनाभिलाषा अस्ति पुत्री त्वमेव मे जीवनाभिलाषा भवती न गच्छतु पुत्री न गच्छतु सत्यं परं मम मनः तु लक्ष्यं प्राप्तुम् अतीव कुलितमस्ति अद्यैव अहं विजया साकं गौरीशिखरं गच्छामि ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय सखी पार्वती बहु अधिक समय व्यतीत जात पुन्हा अभिलाषा पूर्ण न अभवत् अयि विजया भवती तूष्णीं भवतु धैर्यं धारयतु मम अभिलाषा निश्चयेन सफलं भविष्यति सखी पार्वती शीघ्रं करोतु मध्ये मध्ये बहवः हिंसकः पशवः आगच्छति अयि आतुर विजया कथं तव चिन्तनं करोति अयि भोः अहमाश्रमः गतुं जलमिच्छामि सखी विजया पश्यतु यः वटुः अस्ति प्रणाम महोदय आगच्छतु उपविशतु स्वागतम् अभिनन्दनं च अस्ति एषा मम सखी पार्वती अस्ति एषा पतिरूपेण शिवम् इच्छति तस्मात् कारणात् अत्र अरण्ये आगत्य बहु